वदामि भवन्तः अनुवदन्ति। हितोपदेश यो पुस्तकलाई आफ्नो अगाडि राखेर जुसुकैले पनि पाठको अभ्यास गर्न सक्दछ र मङ्गलाचरणबाट हामी पाठ गर्दैछौँ। दोहोऱ्याउनु होला साथमा। सिद्धि साध्ये सतामस्तु प्रसादात् तस्य धूर्जटे। सिद्धि साध्ये सतामस्तु प्रसादात् तस्य धूर्जटे। जाह्नवी फेनलेखेव यन्मूर्ध्नि शशिनक्कला। जाह्नवी फेनलेखेव यन्मूर्ध्नि शशिनक्कला। श्रुतो हितोपदेशोऽयं पाटवं संस्कृतोक्तिषु। श्रुतो हितोपदेशोऽयं पाटवं संस्कृतोक्तिषु। वाचां सर्वत्र वैचित्र्यं नीतिविद्यां ददाति च। वाचां सर्वत्र वैचित्र्यं नीतिविद्यां ददाति च। अजरामरवत् प्राज्ञो विद्यामर्थं च चिन्तयेत्। अजरामरवत् प्राज्ञो विद्यामर्थं च चिन्तयेत्। गृहीत इव केशेषु मृत्युना धर्ममाचरेत्। गृहीत इव केशेषु मृत्युना धर्ममाचरेत्। सर्वद्रव्येषु विद्यैव द्रव्यमाहुरनुत्तमम्। सर्वद्रव्येषु विद्यैव द्रव्यमाहुरनुत्तमम्। अहार्यत्वादनर्घत्वाद् अक्षयत्वाच्च सर्वदा। अहार्यत्वादनर्घत्वाद् अक्षयत्वाच्च सर्वदा। संयोजयति विद्यैव नीचगापि नरं शरीत्। संयोजयति विद्यैव नीचगापि नरं शरीत्। समुद्रमिव दुर्धर्षं नृपं भाग्यमतः परम्। समुद्रमिव दुर्धर्षं नृपं भाग्यमतः परम्। विद्या ददाति विनयं विनयात् याति पात्रताम्। विद्या ददाति विनयं विनयात् याति पात्रताम्। पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्या शस्त्रस्य शास्त्रस्य द्वे विद्ये प्रतिपत्तये। विद्या शस्त्रस्य शास्त्रस्य द्वे विद्ये प्रतिपत्तये। आद्या हास्याय वृद्धत्वे द्वितीया द्रियते सदा। आद्या हास्याय वृद्धत्वे द्वितीया क्रियते सदा। यन्न विभाजने लग्नः संस्कारो नान्यथा भवेत्। यन्न विभाजने लग्नः संस्कारो नान्यथा भवेत्। कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। मित्रलाभः सुहृद्भेदो विग्रहः सन्धिरेव च। मित्रलाभः सुहृद्भेदो विग्रहः सन्धिरेव च। पञ्चतन्त्रात् तथान्यस्मात् ग्रन्थादाकृष्य लिख्यते। पञ्चतन्त्रात् तथान्यस्मात् ग्रन्थादाकृष्य लिख्यते। अनेकसंशयोच्छेदी परोक्षार्थस्य दर्शकम्। अनेकसंशयोच्छेदी परोक्षार्थस्य दर्शकम्। सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। यौवनं धनसम्पत्तिः प्रभुत्वमविवेकिता। यौवनं धनसम्पत्तिः प्रभुत्वम् अविवेकिता। एकैकमप्यनर्थाय किमु यत्र चतुष्टयम्। एकैकमप्यनर्थाय किमु यत्र चतुष्टयम्। कोऽर्थपुत्रेण जातेन यो न विद्वान्न धार्मिकः। कोऽर्थपुत्रेण जातेन यो न विद्वान्न धार्मिकः। कारणेन चक्षुषा किं वा
चक्षुपीडैव केवलम् प्राणेन चक्षुषा किं वा चक्षुपीडैव केवलम् अजातमृतमूर्खाणां वरमाद्यौ न चान्तिमः अजातमृतमूर्खाणां वरमाद्यौ न चान्तिमः सकृद्दुःखकरावाद्यौ अन्तिमस्तु पदे पदे सकृद्दुःखकरावाद्यौ अन्तिमस्तु पदे पदे सजातो येन जातेन याति वंशसमुन्नतिम् सजातो येन जातेन याति वंशसमुन्नतिम् परिवर्तिनि संसारे मृतः को वा न जायते परिवर्तिनि संसारे मृतः को वा न जायते गुणिगणगणनारम्भे न पतति कठिनेषु सम्भ्रमाद्यस्य गुणिगणगणनारम्भे न पतति कठिनेषु सम्भ्रमाद्यस्य तेनाम्बा यदि सुतिनि वदवन्द्या कीदृशी भवति तेनाम्बा यदि सुतिनि वदवन्द्या कीदृशी भवति दाने तपसि शौर्ये च दाने तपसि शौर्ये च यस्य न प्रथितं मनः दाने तपसि शौर्ये च यस्य न प्रथितं मनः विद्यायामर्थलाभे च मातुरुच्चार एव शः विद्यायामर्थलाभे च मातुरुच्चार एव शः वरमेको गुणीपुत्रो न च मूर्खशतान्यपि वरमेको गुणीपुत्रो न च मूर्खशतान्यपि एकश्चन्द्रस्तमोहन्ति न च तारागणोऽपि च एकश्चन्द्रस्तमोहन्ति न च तारागणोऽपि च पुण्यतीर्थे कृतं येन तपक्वाप्यति दुष्करम् पुण्यतीर्थे कृतं येन तपक्वाप्यति दुष्करम् तस्य पुत्रो भवेद्वश्यः समृद्धो धार्मिकः सुधीः तस्य पुत्रो भवेद्वश्यः समृद्धो धार्मिकः सुधीः अर्थागमो नित्यमरो गीता च प्रिया च भार्या प्रियवादिनी च अर्थागमो नित्यमरो गीता च प्रिया च भार्या प्रियवादिनी च वश्यश्च पुत्रोऽर्थकरी च विद्या षड्जीवलोकेषु सुखानि राजन् वश्यस्य पुत्रोऽर्थकरी च विद्या षड्जीवलोकेषु सुखानि राजन् को धन्यो बहुभिः पुत्रैः कुशलापूर्णाढकैः को धन्यो बहुभिः पुत्रैः कुशलापूर्णाढकैः वरमेककुलालम्बी यत्र विश्रूयते पिता वरमेककुलालम्बी यत्र विश्रूयते पिता ऋणकर्ता पिता शत्रुः माता च व्यभिचारिणी ऋणकर्ता पिता शत्रुः माता च व्यभिचारिणी भार्या रूपवती शत्रुः पुत्रशत्रुरपण्डितः भार्या रूपवती शत्रुः पुत्रशत्रुरपण्डितः यस्य कस्य प्रसूतोऽपि गुणवान् पूज्यते नरः यस्य कस्य प्रसूतोऽपि गुणवान् पूज्यते नरः धनुर्वंशविशुद्धोऽपि निर्गुणः किं करिष्यति धनुर्वंशविशुद्धोऽपि निर्गुणं किं करिष्यति आहा पुत्रकनादीतं गता श्वेतासु रात्रिषु आहा पुत्रकनादीतं गता श्वेतासु रात्रिषु तेन त्वं विदुषां मध्ये पङ्के गौरिवसीदसि तेन त्वं विदुषां मध्ये
पङ्के गौरिव सीदसि आहारनिद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणाम् आहारनिद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणाम् धर्मो हि तेषामधिको विशेषो धर्मेण हीना पशुभिः समानाः धर्मो हि तेषामधिको विशेषो धर्मेण हीना पशुभिः समानाः धर्मार्थकाममोक्षाणां यस्यैकोऽपि न विद्यते धर्मार्थकाममोक्षाणां यस्यैकोऽपि न विद्यते अजागलस्तनस्येव तस्य जन्म निरर्थकम् अजागलस्तनस्येव तस्य जन्म निरर्थकम् आयुः च वित्तं च विद्या निधनमेव च आयुः च वित्तं च विद्या निधनमेव च पञ्चैतान्यपि सृज्यन्ते गर्भस्थस्यैव देहिनः पञ्चैतान्यपि सृज्यन्ते गर्भस्थस्यैव देहिनः अवश्यं भाविनो भावा भवन्ति महतामपि अवश्यं भाविनो भावा भवन्ति महतामपि नग्नत्वं नीलकण्ठस्य महाहिशयनं हरेः नग्नत्वं नीलकण्ठस्य महाहिशयनं हरेः यद्भावि न तद्भावि भावि चेन्न तदन्यथा यद्भावि न तद्भावि भावि चेन्न तदन्यथा इति चिन्ताविषग्नोऽयम् अगदः किन्न पीयते इति चिन्ताविषग्नोऽयम् अगदः किं न पीयते यथा ह्येकेन चक्रेण नरथस्य गतिर्भवेत् यथा एकेन चक्रेण नरकस्य गतिर्भवेत् तथा पुरुषकारेण विना दैवन्न सिद्ध्यति तथा पुरुषकारेण विना दैवं न सिद्ध्यति पूर्वजन्मकृतं कर्म तद्दैवमिति कथ्यते पूर्वजन्म कृतं कर्म तद्दैवमिति कथ्यते तस्मात् पुरुषकारेण यत्नं कुर्यादतन्द्रितः तस्मात् पुरुषकारेण यत्नं कुर्यात् तन्द्रितः न दैवमपि सञ्चिन्त्य त्यजेदुद्योगमात्मनः न दैवमपि सञ्चिन्त्य त्यजेदुद्योगमात्मनः अनुद्योगेन तैलानि तिलेभ्यो नाप्तुमर्हति अनुद्योगेन तैलानि तिलेभ्यो नाप्तुमर्हति उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः दैवेन देयमिति का पुरुषा वदन्ति उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः दैवेन देयमिति का पुरुषा वदन्ति दैवं निहत्य कुरु पौरुषमात्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः दैवं निहत्य कुरु पौरुषमात्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः यथा मृत्पिण्डतः कर्ता कुरुते यद्यदिच्छति यथा चिन्तता कर्ता कुरुते यद्यदिच्छति एवमात्मकृतं कर्म मानव प्रतिपद्यते एवमात्मकृतं कर्म मानव प्रतिपद्यते काकतालीयवत् प्राप्तं दृष्ट्वापि निधिमग्रतः काकतालीयवत् प्राप्तं दृष्ट्वापि निधिमग्रतः न स्वयं दैवमादत्ते पुरुषार्थमपेक्षते न स्वयं दैवमादत्ते पुरुषार्थमपेक्षते उद्यमेन हि सिद्ध्यन्ति
कार्याणि न मनोरथैः उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः माता शत्रुपिता वैरी येन बालो न पाठितः माता शत्रुपिता वैरी येन बालो न पाठितः न शोभते सभा मध्ये हंस मध्ये बको यथा न शोभते सभा मध्ये हंस मध्ये बको यथा रूपयौवनसम्पन्ना विशालकुलसम्भवाः रूपयौवनसम्पन्ना विशालकुलसम्भवाः विद्याहीना न शोभन्ते निर्गन्धा इव किंशुकाः विद्याहीना न शोभन्ते निर्गन्धा इव किंशुकाः पुस्तकेषु च नाधीतं गुरुसन्निधौ पुस्तकेषु च नाधीतं गुरुसन्निधौ न शोभते सभा मध्ये जारगर्भ इव स्त्रियाः न शोभते सभा मध्ये जारगर्भ इव स्त्रियाः काचकाञ्चन संसर्गात् धत्ते मारकतीं द्युतिम् काञ्चन संसर्गात् धत्ते मारकतीं द्युतिम् तथा सत्सन्निधानेन मूर्खो याति प्रवीणताम् तथा सत्सन्निधानेन मूर्खो याति प्रवीणताम् हीयते हि मतिस्तात हीनैः सह समागमात् हीयते हि मतिस्तात हीनैः सह समागमात् समैश्च समतामेति विशिष्टैश्च विशिष्टताम् समैश्च समतामेति विशिष्टैश्च विशिष्टताम् न द्रव्ये निहिता काचित् क्रिया फलवती भवेत् न द्रव्ये निहिता काचित् क्रिया फलवती भवेत् न व्यापारशते नापि सुखवत् पाठ्यते वकः न व्यापारसते नापि सुखवत् पाठ्यते वकः अस्मिस्तु निर्गुणं गोत्रे नापत्यमुपजायते अस्मिन्सु निर्गुणं गोत्रे नापत्यमुपजायते आकरे पद्मरागाणां जन्म काचमणे कुतः आकरे पद्मरागाणां जन्म काचमणे कुतः कीटोऽपि सुमनः संगात् आरोहति सतां शिरः कीटोऽपि सुमनः संगात् आरोहति सतां शिरः अस्मापि याति देवत्वं महद्भिः सुप्रतिष्ठितः अस्मापि याति देवत्वं महद्भिः सुप्रतिष्ठितः यतोदयगिरेर्द्रव्यं सन्निकर्षेण दीप्यते यतोदयगिरेर्द्रव्यं सन्निकर्षेण दीप्यते तथा सत्सन्निधानेन हीनवर्णोऽपि दीप्यते तथा सत्सन्निधानेन हीनवर्णोऽपि दीप्यते गुणा गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्यतो या प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः आस्वाद्यतो या प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयः काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन च मूर्खाणां निद्रया कलहेन वा व्यसनेन च मूर्खाणां निद्रया कलहेन वा असाधना वित्तहीना
बुद्धिमन्तः सुहृत्तमाः असाधना वित्तहीना बुद्धिमन्तः सुहृत्तमाः साधयन्त्याशु कार्याणि काककूर्ममृगाकुवत् साधयन्त्यासु कार्याणि काककूर्ममृगाकुवत् शोकस्थानसहस्राणि भयस्थानशतानि च शोकस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढम् आविशन्ति न पण्डितम् दिवसे दिवसे मूढम् आविशन्ति न पण्डितम् उत्थायोत्थाय बुद्धव्यं महद्भयमुपस्थितम् उत्थायोत्थाय बोधव्यम् महद्भयमुपस्थितम् मरणव्याधिशोकानां किमद्य निपतिष्यति मरणव्याधिशोकानां किमद्य निपतिष्यति कङ्कणस्य तु लोभेन मग्नः पङ्केषु दुस्तरे कङ्कणस्य लोभेन मग्नः पङ्केषु दुस्तरे वृद्धव्याघ्रेण सम्प्राप्तः पथिकः सन्मृतो यथा वृद्धव्याघ्रेण सम्प्राप्तः पथिकः सन्मृतो यथा अनिष्टादिष्टलाभेऽपि न गतिर्जायते शुभा अनिष्टादिष्टलाभेऽपि न गतिर्जायते शुभा यत्रास्ते विषसंसर्गो मृतं तदपि मृत्यवे यत्रास्ते विषसंसर्गो मृतं तदापि मृत्यवे असंशयमनारुह्य नरो भद्राणि पश्यति न संशयमनारुह्य नरो भद्राणि पश्यति संशयं पुनरारुह्य यदि जीवति पश्यति संशयं पुनरारुह्य यदि जीवति पश्यति ईज्याध्ययनदानानि तपःसत्यं धृतिक्षमा ईज्याध्ययनदानानि तपःसत्यं धृतिक्षमा अलोभ इति मार्गोऽयं धर्मस्याष्टविधः स्मृतः अलोभ इति मार्गोऽयं धर्मस्याष्टविधः स्मृतः तत्र पूर्वश्चतुर्वर्गो दम्भार्थमपि सेव्यते तत्र पूर्वचतुर्वर्गो दम्भार्थमपि सेव्यते उत्तरस्तु चतुर्वर्गो महात्मन्येव तिष्ठति उत्तरस्तु चतुर्वर्गो महात्मन्येव तिष्ठति गतानुगतिको लोकः कुट्टनीमुपदेशिनीम् गतानुगतिको लोकः कुट्टनीमुपदेशिनीम् प्रमाणयति नो धर्मे यथा गोघ्नमपि द्विजम् प्रमाणयति नो धर्मे यथा गोघ्नमपि द्विजम् मरुत्स्थल्यां यथा वृष्टिः क्षुधार्ते भोजनं तथा मरुस्थल्यां यथा वृष्टिः क्षुधार्ते भोजनं तथा दरिद्रे दीयते दानं सफलं पाण्डुनन्दनः दरिद्रे दीयते दानं सफलं पाण्डुनन्दनः